वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् ॐ शान्तिः शान्तिः शान्तिः। एतावत्पर्यन्तं तत्शिलादि कर्तृर्थे विहिताः ये प्रत्ययाः तेषां विचारं वयं कृतवन्तः। जितने मतलब कर्तार्थ में वो थे तत्शिलादि कर्तृर्थे क्विप् प्रत्यय पर्यन्तं तत्शिलादि कर्तृर्थे प्रत्ययः विहितः। तत्र एव यस्मात् धातुः क्विप् प्रत्यये विहितः तस्यैव उपकारकं सूत्रद्वयम् अग्रे लिखितं। यथा राल्लोपः इति सूत्रस्य उपयोगः कुत्र आसीत्? धुर्वी धातुः क्विप् प्रत्यये विहिते सति तत्र वकारलोपाय राल्लोप इति सूत्रमागतं। तथा च वार्तिकेन यदा प्रच धातोः क्विप् प्रत्यये विहितः तत्र तुकासहितस्य छस्य स्थाने षकार आदेश विधानाय छ्योः षुडनुनासिके च इति सूत्रस्य विचारः कृतः। इत्युक्ते एतावत्पर्यन्तं कर्तृर्थे विहिताः ये प्रत्ययाः तेषामेव विचारः अभवत्। इतः अग्रे विचारः अस्माभिः सम्प्रति कर्तव्यः अस्ति। ज्ञातम् एतावत्पर्यन्तं? करण अर्थे केभ्यश्चित् धातुभ्यः ष्ट्रन् प्रत्यय विधानाय सूत्रम् अग्रिमं प्रवर्तते। दाम्नीशस दाम्नीशस युयुजुस् युयुजस् तु तुद सी सिच मिह पत दश नहः करणे। दाम्नीशस युयुज स्तु तुद सी सिच मिह पत दस नह करणे। दाम नी शस युयुजस्तु तुद सी सिच मिह पत दश नः नहः। पंचमी भक्ति एकवचनं त्रयोदश धातवः सन्ति अत्र। करणे सप्तमी भक्तेः एकवचनम्। एतेभ्यः त्रयोदशभ्यः धातुभ्यः करण अर्थे ष्ट्रन् प्रत्ययः स्यात्। करणार्थे कथं धातवः सन्ति पुनः शृण्वन्तु। दाप् प्लवने दाप् धातुः, तदनन्तरं नी नियप्रापणे, शस हिंसायां, यु मिश्रणयोः, तदनन्तरं युज युजिर्योगे, तदनन्तरं ष्टुय్ स्तुतौ, तुद व्यथने, शिय बन्धने, शिचक्षरणे, मिह सेचने, पत्लृपत्तने पतने, दंश दशने, णः बन्धने। कति धातवः सन्ति? चतुर्दश। त्रयोदश धातवः सन्ति। एभ्यः त्रयोदशभ्यः धातुभ्यः करणार्थे ष्ट्रन् प्रत्ययः स्यात्। दाबादेः ष्ट्रन् स्यात् करणार्थे। दाबादेः दाप् आदिर् यस्य धातुसमूहस्य तस्मात् धातुसमुदायात् दाबादेः दाप् आदिभ्यः धातुभ्यः ष्ट्रन् प्रत्ययः स्यात् करणार्थे। यथा विग्रहम् अत्र दीयते दाति अनेन, दाति अनेन। दो अवखण्डने दाप् लवने, दाप् लवने, लवनम् इत्युक्ते कर्तनं, छेदनं, छेदनं लवनं कर्तनम् अस्मिन् अर्थे वर्तते दाप् धातुः। अदादिगणस्य धातुः अयं दाति दातः दान्ति। दाति अनेन, अनेन दाति, अनेन लुनाति, तद्वर्तते दात्रं। दात्रं हंसुली यद्वर्तते इत्युक्ते यः लौह का तत्र किं वर्तते
कृष्ण काष्ठस्य यः कार्यं करोति जी। तस्य नाम किं वर्तते संस्कृतभाषायां? त्वष्टा, तक्षकः, तक्षन् प्रातिपदिकं तक्षा, तक्षा तक्षाणौ तक्षाणः, तक्षा वर्तते। इत्युक्ते काष्ठस्य सम्बन्धिनः कार्याणि यः करोति, काष्ठस्य सम्बन्धीनि कार्याणि यः करोति, काष्ठनिर्मितानि वस्तूनि यः निर्माति, काष्ठेभ्यः वस्तूनि यः निर्माति सः भवति तक्षा। तस्य यद् वर्तते उपकरणं, कुठारवत् एव उपकरणं भवति काष्ठस्य, किं तत्र मृदुकरणाय, काष्ठस्य यदा मृदुकरणं भवति तदा तस्मिन् समये सः यद् उपकरणम् उपयुनक्ति तदुपकरणं भवति दात्रम्। अथवा कृषकः अपि सस्यस्य कर्तनाय यत् प्रयुनक्ति तदपि दात्रम् इति स्वीक्रियताम्। दाति अनेन इति दात्रं। द्रुदाय दाने धातोः ष्ट्रन् प्रत्ययः भवति प्रकृतेन सूत्रेण। अलौकिक विग्रहः कथं भवति? दाप् ष्ट्रन्, एतावत् एव अलौकिक विग्रहः। दाप् ष्ट्रन्, ष्ट्रन् प्रत्ययस्य आदिभूतः यः षकारः वर्तते तस्य शः प्रत्ययस्य इति सूत्रेण इत् संज्ञा भवति। तस्य इत् संज्ञायां लोपे सति अवशिष्टः यः टकारः ट्रन्, ट्रन् तत्र टकारः वर्तते तस्य स्थाने टकारः भवति। यतः निमित्तापाय नैमित्तिकस्यापि अपायः। षकारः पूर्वमासीत्, अतः ष्टुनाष्टुः सूत्रेण टकारस्य स्थाने टकार आदेशः जातः आसीत्। इदानीं यदा षकारः लुप्तः, अतः निमित्तापाय नैमित्तिकस्य अपायः इति सूत्रेण त्रन्, षकारे जाते सति किम् अवशिष्यते? त्रन्। तत्रापि नकारस्य इति संज्ञा भवति हलन्त्यं सूत्रेण। प्रत्ययः वर्तते त्र, दा धातुः, दात्र इति प्रातिपदिकम्। अस्य प्रातिपदिकस्य प्रथमा विभक्तौ एकवचने किं रूपं? दात्रं, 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 दात्रे, दात्राणि। णीय प्रापणे धातोः करणार्थे ष्ट्रन् प्रत्यये कृते सति नी ष्ट्रन्, ष्ट्रन् प्रत्ययस्य त्र अवशिष्यते। सार्वधातुकार धातुकयोः सूत्रेण गुणः भवति। नेत्र प्रातिपदिकस्य प्रथमा विभक्तौ एकवचने नेत्रं, नयति अनेन इति नेत्रम्। वयं यत्र कुत्रापि गच्छामः, केन गच्छामः, यद्यपि पद्भ्यां गच्छामः ततोपि नेत्रे एव मार्गदर्शनं कुरुतः। अतः वयं तद्दृष्ट्वा एव नेत्रेण विहाय अपि स्वच्छन्दतया न भवति तस्ततः गमनं, तत्र बन्धनानि सन्ति। यः अन्धः वर्तते तस्य कृते वयं यथा यत्र कुत्रापि गन्तुं शक्नुमः तथैव। बहिर्गच्छतु। नेत्रं, नयति अनेन इति नेत्रम्। अग्रे तृतीयः धातुर्कः वर्तते? शस धातु। शस हिंसायां शसति, शसतः सन्ति। अस्मात् धातोः करणार्थे ष्ट्रन् प्रत्यये भवति। ष्ट्रन् प्रत्ययस्य त्र अवशिष्यते। शस् त्र, त्र प्रत्ययः वलादिः वर्तते। तेन अत्र आर्धधातुकस्येड् वलादेः इति सूत्रेण इडागमः प्राप्तः। दाप् धातु अनिट् आसीत्, णीय प्रापणे धातुः अपि अनिट्, अतः तत्र इडागमस्य शङ्का न उत्पन्ना। किन्तु शस् धातु तु सेट् वर्तते, अतः अस्मात् धातोः इडागमः स्यात् इति शङ्कायां तत्र इडागमस्य निषेधाय सूत्रमिदं प्रवर्तते। तीतु त्र तथ सीसु सरकसेषु च। तीतु त्र तथ सीसु सरकसेषु च। तीतु त्र तथ सीसु सरकसेषु सप्तमी विभक्ते बहुवचनं। च इति अव्ययम्। ती
तु तु त्र त थ सि सु सर क स 10 प्रत्ययाः सन्ति। जी एतेषां 10 कृत प्रत्ययानाम् इडागमः न न भवति। स्यात्। एषां दशानां कृत प्रत्ययानाम् इण् न स्यात्। एतेषां दशानां प्रत्ययानाम् इडागमः न न स्यात्। स्यात्। यद्यपि सप्तमी विभक्तिर्वर्तते जी किन्तु अर्थः षष्ठी विभक्तेः कृतः। अत्रापि तथैव समाधानं कर्तव्यम् अस्माभिः। धातुभ्यः यदा एते प्रत्ययाः परिवर्तन्ते तदा एतेषाम् इडागमः न स्यात्। अत्र किं भवति, यत् सप्तम्यन्तं तस्यैव षष्ठन्ते विपर्यासः भवति, परिणामः भवति। यथा डः सि धुट् सूत्रस्य कः अर्थः? दात् प्रत्ययस्य सस्य दुर्वा। सस्य दुड्वा सि तत्र सप्तम्यन्तः, जी। सप्तम्यन्तं पदं। जी। ततोपि तत्र किं भवति, षष्ट्यन्तं। सप्तम्यन्तस्य स्थाने षष्ठन्तपरिणामः भवति। जी तेन येषां दशानां कृत्प्रत्ययानाम् इण् न स्यात्। एते ये 10 प्रत्ययाः सन्ति तत्र इडागमः न भवति। जी सर्वेषाम् उदाहरणानि टिप्पण्यां लिखितानि सन्ति। यथा क्तिन् क्तिच् प्रत्यये परे सति इडागमः न भवति। दीप्तिः इति तत्र उदाहरणं। तुन् प्रत्यये परे सति शीयबन्धने धातोः इडागमः न भवति। जी सेतुः इति रूपं सिद्ध्यति। जी यद्यपि शीय धातुः सेट् वर्तते अनिट् वा। ऊद्री दन्तर्यौतिरुक्ष्णु शीङ् स्नु नुक्षु श्विडिङ् श्रीभिः ब्रिङ् व्रीभ्याञ्च विनयकाचो जन्तेषु निहताः स्मृताः इति तु धातु तु अनिट् वर्तते। किन्तु अपरम् अत्र उदाहरणं बोद्धव्यं सेट् धातोः। तथा तत्र अपरम् उदाहरणं दत्तं सक्तुः सच धातोः तुन् प्रत्यये कृते सति अत्र तु इडागमः प्राप्तः। जी तुन् विधायकम् औणादिकसूत्रं तत्र दत्तमस्ति। औणादिसूत्रं जी सित नि सि तनि गमि मसि सचि अवि धाय् कृषिभ्यस्तुन् इति सूत्रेण तुन् प्रत्यये विधीयते। जी तत्र केचन धातवः सेटः अपि सन्ति। जी ततोपि तुन् प्रत्यये परे सति इडागमः न भवति इति सूत्रेण निषिद्धम्। तृतीयः प्रत्ययः वर्तते त्र प्रत्ययः, यस्य विचारं वयं सम्प्रति कुर्वन्तः स्मः। जी तत् सूत्रमेव ष्ट्रन् प्रत्ययविधायकं सूत्रं। जी दाम्नि शसयुयुजस्तु तुद सि सिचमिह पतदशनः करणे करणे। तदनन्तरं चतुर्थः प्रत्ययः वर्तते त प्रत्ययः। जी त प्रत्ययस्य उदाहरणं दत्तमत्र हस्तः हस्तः इति उदाहरणं। जी हस धातोः त प्रत्यये कृते सति किं भवति, हस्तः। इत्युक्ते निष्ठा प्रत्ययः अपि अत्र निष्ठा प्रत्ययस्य ग्रहणं न कर्तव्यम्। उणादि त प्रत्ययस्यैव अत्र ग्रहणं क्रियते। अन्यथा हस धातोः हसितम् इति रूपं भवति। उणादि प्रत्ययस्य कृते एव इडागमस्य निषेधः। तदनन्तरं पञ्चमः प्रत्ययः वर्तते थ प्रत्ययः। अयमपि प्रत्ययः उणादि वर्तते। क्थन् हन् धातोः क्थन् प्रत्यये कृते सति हथः इति रूपं। मन्य हनि द्वौ अत्रापि हन् धातुः तु अनिट् एव अस्ति। अतः इडागमस्य अत्र तु प्राप्तिः एव नासीत्। किन्तु तत्तु तत्रापि कश्चन धातुः सेट् स्यात्। अतः तत्र निषेधाय सूत्रे उक्तं थ प्रत्ययस्यापि इडागमः न भवति। हनि कुशि कुश धातुः अपि शान्तेषु कृश त्विष तुष दुष द्विष पुष पुष विष श्लिष्षु शिष्य कुश धातुः तु सेट् वर्तते। अतः कुश धातोः थन् प्रत्यये कृते सति उदाहरणं दत्तं कुष्ठं। किम् उदाहरणं दत्तं, कुष्ठम्। अत्र इडागमः प्राप्तः। अयम् इडागमः प्रकृतेन सूत्रेण निषिध्यते। थ प्रत्ययस्य इडागमः न स्यात् इति उक्तम्।
तथा च अग्रे प्रत्यय वर्तते सी प्रत्ययः जी कुश धातु एव सी प्रत्यय कृते सति कुक्षिः इति रूपं भवति। जी अत्रापि इडागमः प्राप्तः प्रकृतेन सूत्रेण तस्य निषेधः कृतः। अग्रे प्रत्यय वर्तते सु इष धातोः सु प्रत्यय कृते सति इक्षुः इति रूपं भवति। जी किं रूपं भवति? इक्षु। इक्षुः षडहो कः सी सूत्रेण ककारादेशः भवति आदेशप्रत्यययोः जी इक्षुः इडागमस्य निषेधः अत्र। कः प्रत्ययः कस्मात् धातोः विहितः? सु इत्यत्र कः प्रत्ययः कस्मात् धातोः विहितः? सुप्रत्यय इष् धातु ईश धातोः सु प्रत्यये विहित विहिते सति जी इक्षुः इति उदाहरणम्। जी तदनन्तरम् अग्रिमः प्रत्ययः वर्तते सर अश धातोः अशुङ् व्याप्तौ धातोः सर प्रत्यये कृते सति भवति अक्षरः वा अक्षरम्। अश धातोः सर प्रत्यये अक्षरम्। अत्रापि इडागमः प्राप्तः किन्तु प्रकृतेन सूत्रेण इडागमस्य निषेधः कृतः। अग्रे प्रत्ययः वर्तते कन् प्रत्ययः। जी इन भी का पा शल्य ति मर्चिभ्यः कन् इति उणादिसूत्रमत्र लिखितम्। जी इण गतौ धातुर्वर्तते इ भी भये धातुः का धातुः पा धातुः तदनन्तरं शल धातुः अत धातुः अर्च धातुः। अत्र केचन धातवः सेटः अपि सन्ति। उदाहरणं दत्तमस्ति शल्कः शल् धातुः कन् प्रत्यये कृते सति भवति शल्कः। अत्र तु इडागमः प्राप्तः जी तस्य निषेधः प्रकृतेन सूत्रेण कृतः। तदनन्तरं सप्रत्ययस्य उदाहरणं वत्सः वद धातोः सप्रत्यये कृते सति रूपं भवति वत्सः। अत्रापि इडागमः प्राप्तः किन्तु प्रकृतेन सूत्रेण तस्य निषेधः कृतः। अनेन प्रकारेण 10 प्रत्ययाः सन्ति। येषाम् आर्धधातुकस्य इडबलादेः इति सूत्रेण इडागमः प्राप्तः किन्तु प्रकृतेन सूत्रेण तस्य निषेधः क्रियते। 10 उदाहरणानि एकस्मिन् श्लोके दत्तानि सन्ति अधस्तात्। वृद्धिस्तन्तुश्च योत्रञ्च गर्तः काष्ठं वृषिस्तथा जागृशुर्धूसरोर्कश्च हर्षश्चेत्य गृहादिषु। वृद्धिः 3 प्रत्ययस्य उदाहरणं वृद्धिः अत्र इडागमः न जातः। तन्तुः तुन् प्रत्ययस्य उदाहरणं। तदनन्तरं योत्रम् एतद् उदाहरणं तु उपरि अपि वर्तते। यु धातोष्ट्रन् प्रत्यये कृते सति योत्रं भवति। गर्तः त प्रत्ययस्य उदाहरणं काष्ठं थ। वृषिः सि प्रत्ययस्य उदाहरणं। जागृशुः सु प्रत्ययस्य उदाहरणं। धूसर सर प्रत्यय अर्कः क प्रत्यय हृषः स प्रत्यय इति अग्रहादिषु इत्युक्ते ग्रहादि गणपठितेभ्यः धातुभ्यः तु इडागमः भवत्येव। एते प्रत्ययाः यदि ग्रहादि धातुभ्यः भवन्ति चेत् तत्र तु इडागमः भवत्येव। अस्य सूत्रेण निषेध प्रकृतिसूत्रेण तेन अनेन सूत्रेण तत्र निषेधः न भवति। अच्छा ग्रहादिषु ग्रहणे यतः अस्य निषेधकं वार्तिकं वर्तते। सूत्रस्य अपवादभूतं वार्तिकं वर्तते। ती तु त्रेषु अग्रहादीनाम् इति वक्तव्यं। तत्रापि सर्वेषु प्रत्ययेषु न किन्तु ती प्रत्ययः तु प्रत्ययः त्र प्रत्ययश्च इति एतेषां त्रयाणां प्रत्ययानाम् इडागमः भवत्येव ग्रहादि गणपठितेभ्यः धातुभ्यः। अन्येषां कृते निषेधः ग्रहादिभ्यः धातुभ्यः निषेधः न भवति। सः अपि निषेधः केवलं त्रयाणां प्रत्ययाणां कृते निषेधः न भवति इति वार्तिककारेण तत्र उक्तमस्ति। यथा ग्रह धातुः 3 प्रत्यये कृते सति भवति निगृहीतिः। किं भवति? निगृहीतिः निपठीतिः उपस्निहीतिः 3 प्रत्यये अपि अत्र इडागमः कृतः एव। अतः ग्रहादि धातून् विहाय अन्येषां धातूनां कृते अत्र इडागमस्य निषेधः कृतः अस्ति। धातूनां किं धातुभ्यः एतेषां प्रत्ययानाम् इडागमस्य निषेधः
दशानां प्रत्ययानाम् इडागमस्य त्रीणि धातुं विहाय निषेधः। त्रीणि प्रत्ययं विधाय धातुं विधाय प्रत्यय ती तूत्र त्र एतेषां प्रत्ययानाम् इडागमः भवत्येव ग्रहादि धातुभ्यः यदि एते प्रत्यया विहिताः सन्ति चेत्। अन्यथा यदि ग्रहादयः धातवः न वर्तन्ते चेत् तेभ्यः सर्वेभ्यः धातुभ्यः एतेषां दशानां प्रत्ययानाम् इडागमः न भवति। ग्रहादीनामपि केवलं त्रयाणां प्रत्ययानामेव इडागमः विहितः वार्तिकारेण। अन्ये प्रत्ययाः यदि ग्रहादिगणपठितेभ्यः धातुभ्यः भवन्ति तत्र इडागमस्य निषेधः एव भवति, तत्र इडागमः न भवति इत्यपि ज्ञातव्यम्। अत्र केवलं प्रत्ययत्रये एव निषेधस्य निषेधः कृतः, इत्युक्ते इडागमः विहितः। अस्तु, वयम् अग्रे एव चलामः। शस् धातोः ष्ट्रन् प्रत्यये कृते सति शस् त्र प्रत्ययावशिष्टः शस्त्र इति प्रातिपदिकं प्रथमा विभक्तेः एकवचने रूपं भवति शस्त्रं। शसति अनेन इति शस्त्रं, येन हिंसां करोति तद् भवति शस्त्रं। यत्किमपि वर्तते, असिः खड्गः वर्तते, धनुः वर्तते, तत्सर्वं शस्त्रं भवति। यु धातोः ष्ट्रन् प्रत्यये कृते सति यु त्र इति स्थिते सार्वधातुकार धातुकयोः सूत्रेण गुणः भवति। योत्र प्रातिपदिकस्य प्रथमा विभक्ते एकवचने रूपं भवति योत्रम्। योत्रम् अस्य अर्थः यौति इति, यौति अनेन इति योत्रम्। योत्र शब्दस्य अर्थः शकटं वर्तते। शकटस्य यः अग्रिमः एकं काष्ठं वर्तते, यत् काष्ठं उभयोः वृषयोः स्कन्धस्य उपरि स्थाप्यते, यत् काष्ठं जू इति उच्यते। तत्र बन्धनाय या रज्जुः वर्तते तस्य नाम वर्तते योत्रम्। बन्धन रज्जु यः वर्तते तस्य नाम वर्तते योत्रम्। यौति अनेन इति योत्रम्। ष्ट्रन् प्रत्यय उणादि अस्ति? उणादिः नास्ति, तत्र तु वार्तिकारे किं सूत्रकारेणैव विहितः। उणादि इत्युक्ते किं भवति, तत्र वार्तिकारेण तस्य सूत्रकारेण तस्य विधानं न कृतम्। अयं प्रत्ययः तु सूत्रकारेणैव विहितः न वा? ताम्नि शसयु युजस्तु तुद सी सी च मिह दशनः करणे। इदं सूत्रम् उणादिसूत्रं नास्ति, अष्टाध्यायी सूत्रं वर्तते इदम्। योत्रम् युज धातोः ष्ट्रन् प्रत्यये कृते सति योक्त्रम्। पुगन्तलघुपदस्य च सूत्रेण गुणः भवति। चोः कुः सूत्रेण कुत्वं भवति। खरि च सूत्रेण पुनः चर्त्वम्। योक्त्रम्। योक्त्रं शब्दस्यापि सः एव अर्थः यः योत्रम् इति शब्दस्य आसीत्, इत्युक्ते बन्धनरज्जुः एव। यजूः वर्तते वा यद् युगं, तस्य नाम किं वर्तते? युगं। यत् काष्ठं वृषभाणां स्कन्धे स्थाप्यते तस्य काष्ठस्य नाम किं वर्तते? युगं। तेन युगेन सह बन्धनाय या रज्जुः वर्तते तस्याः रज्ज्वाः नाम वर्तते योक्त्रम्। तस्याः रज्ज्वाः नाम वर्तते योक्त्रम् इति। युज धातोः ष्ट्रन् प्रत्ययस्य विचारः सम्पन्नः। अग्रे वर्तते स्तु धातुः। स्तु धातोः ष्ट्रन् प्रत्यये कृते सति ष्ट्रन् प्रत्ययस्य त्र अवशिष्टः। स्तु त्र सार्वधातुकार धातुकयोः सूत्रेण गुणे सति स्तोत्र। पुनः प्रथमायाः एकवचने स्तोत्रम्। स्तूयते अनेन, येन स्तुतिः क्रियते तत् भवति स्तोत्रम्। कस्यापि दैवतस्य प्रशंसा येन क्रियते तत् तस्य देवस्य भवति स्तोत्रम्। स्तोत्राणि सन्ति न वा? बहूनि स्तोत्राणि वर्तन्ते स्त्रीलिङ्गे अपि स्तोत्रम्। या कस्य देव्या
तदपि स्तोत्रमेव भवति। देवी स्तोत्रं, सरस्वती स्तोत्रं, विष्णुस्तोत्रं, श्रीकृष्णस्तोत्रं, श्रीरामस्तोत्रं, तत्र तत्र तेषां देवानां प्रशंसा येन क्रियते तस्य देवस्य स्तोत्रम्। तुद धातुर्वर्तते। तुद धातोःष्ट्रन् प्रत्यये कृते सतिष्ट्रन् प्रत्ययस्य त्र अवशिष्यते। तुद त्र पुगन्तलघुपदस्य च सूत्रेण गुणः भवति। तोत्रम् खरि च सूत्रेण धातोः दकारस्य स्थाने तकारः भवति। तोत्रम् स्तोत्रं तुदति अनेनेति स्तोत्रम्। स्तोत्र शब्दस्य अर्थः भवति चाबुक्, किम् उक्तं, दण्डः। वृषभादीनां प्रेरणाय यः दण्डः वर्तते स भवति स्तोत्रम्। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणे, गीतायाः प्रारम्भे उक्तं न वा? प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणे। अग्रे भवन्तः अपि न जानन्ति वा? प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणे। श्रीकृष्णाय नमः इति नमस्कारः तत्र कृतः। नमोऽस्तुते व्यासविशालबुद्धे उल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो जानमयप्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये जानमुद्राय कृष्णाय गीतामृतदुहे नमः। जानमुद्राय कृष्णाय गीतामृतदुहे नमः। गीता रूपम् अमृतं यः दोहितवान्, गीतामृतस्येन दोहनं कृतं, तस्मै श्रीकृष्णाय नमः। सः कीदृशः वर्तते? प्रपन्नानां शरणागतानां कृते पारिजातस्वरूपः वर्तते। शरणागतानां प्रपन्नपारिजातः। तथा पारिजातः वृक्षः वर्तते। स पुष्पैः पुष्पाणां सुगन्धेन सर्वेषां कृते आनन्दम् उत्पादयति। तथैव यः भक्तानां रक्षणं करोति, तेषां दुःखं संहरति, नाशयति, सः भगवत् श्रीकृष्णः वर्तते प्रपन्नानां पारिजातकः। स्तोत्रवेत्रैकपाणये भगवतः एकस्मिन् हस्ते स्तोत्रं वर्तते, अपरस्मिन् हस्ते वेत्रं वर्तते। स्तोत्रं वेत्रं च इत्यत्र भिन्नं भिन्नम् उक्तमस्ति। स्तोत्रवेत्रैकपाणये स्तोत्रं तद् चाबुक, तद् एकं स्तोत्रवेत्र। वेत्र अपि भवति दण्डः। स्तोत्रवेत्र एकपाणये, स्तोत्रवेत्रैकपाणये। एकस्मिन् हस्ते यद्वर्तते अपरस्मिन् हस्ते किम् आसीत्? तद् रज्जुः, अश्वानां रज्जुः। यदा भगवान् सारथी आसीत् तस्य कालस्य दर्शनं तस्मिन् श्लोके कृतमस्ति। एकस्मिन् हस्ते तु स्तोत्रं, तदेव वेत्रम् इति गृहीत्वा, यत् वेत्रम् इत्युक्ते वेणुदण्डः वर्तते, बांसनिर्मितः यः दण्डः, तदेव स्तोत्रं। तद् अस्ति एकस्मिन् हस्ते यस्य, इत्युक्ते वामहस्ते अश्वानां रज्जुः, दक्षिणहस्ते स्तोत्रं तत् आसीत्। अस्तु, स्तोत्रं शब्दस्य अर्थः चाबुक्। पशूनां प्रेरणाय यः दण्डः वर्तते हस्ते, चालकः स्थापयति, तस्य नाम वर्तते स्तोत्रम्। अग्रे शीयबन्धने धातोष्ट्रन् प्रत्यये कृते सति भवति सेत्रम्। सेत्रम् सिनोति अनेन इति सेत्रम्। येन बन्धनं क्रियते तद् भवति सेत्रम्। सेत्रम् इत्युक्ते भवति बेडी। बन्धनं क्रियते हस्ते, यदि तस्य हस्तयोः पादयोः यदि तेन बन्धनं क्रियते तदा सः इतस्ततः गन्तुं न शक्नोति। अतः सेत्रम् अस्य अर्थः वर्तते बेडी। बेडी इति भवति तत्र अन्यभाषायां। तस्य पुनः अपरः कश्चन शब्दः अपि वर्तते, न स्मरामि अहम् इदानीं संस्कृतभाषायां।
पाशः इति अपि लौहपाशः, किन्तु तद् पाशः तु किं भवति, पाशः भिन्नः वर्तते, केवलं तत्र बेडी इत्यस्य कृते कश्चन शब्दः अस्ति। अस्तु, अत्र यत् अर्थः बोद्धव्यः तावत्पर्यन्तमेव अस्माकं गतिः समीचीना पर्याप्ता। सेत्रं, सेत्रम् इत्युक्ते बन्धनसाधनं यद् वर्तते, येन बन्धनं क्रियते, जी तत् सेत्रं। जी तदनन्तरं वर्तते सेक्त्रं। सेक्त्रम सिचक्षरणे धातोः त्रन् प्रत्यये कृते सति सेक उगन्तलघुपधस्य च सूत्रेण गुणः, जी चोः कुः सूत्रेण कुत्वं भवति। जी सेक्त्रं, सेक्त्रम् अस्य अर्थः वर्तते सेचनस्य कृते यद् यन्त्रं वर्तते, पात्रं वा, यत्र येन सेचनं क्रियते वा यत्र सेचनं क्रियते तद् भवति सेक्त्रम्। त्रम करणार्थे वस्तुतः प्रत्ययः विहितः, जी अतः सिञ्चति अनेन इति सेक्त्रम्। येन सेचनं क्रियते, केनचन पात्रेण वयं वृक्षेभ्यः जलं यच्छामः, तद् यत् पात्रं तत् पात्रमेव सेक्त्रम सेक्त्रं। सिञ्चनपात्रं, सेचनपात्रं, सिञ्चन सेचनपात्रं सेक्त्रं। मेढ्रं, मिह धातोः ष्ट्रन् प्रत्यये कृते सति, मिह सेचने अस्मात् धातोः ष्ट्रन् प्रत्यये कृते सति त्र प्रत्ययः अवशिष्यते। उगन्तलघुपधस्य च सूत्रेण गुणः भवति मेह, हकारस्य स्थाने होढः सूत्रेण ढकारः भवति। जी पुनः त्रन् प्रत्ययस्य तकारस्य स्थाने अपि झषस्तथोर्धोधः सूत्रेण धकारः। जी ष्टुनाष्टुः सूत्रेण ढकारः। स्थितिः का जाता, मेढ मे ढ ढ तो हो जाएगा ना, फिर ढूढ़े लोग मेढ ढ्र, ढ मेढ ढ्र इति स्थितिः। ढोडे लोपः सूत्रेण पूर्वस्य ढकारस्य लोपः, मेढ्र। ढ सुप्रत्यये कृते सति मेढ मेढ्रं, ड्रम। नपुंसकलिङ्गे मेढ्रं। मेहति अनेन इति मेढ्रं। मेढ्रं, येन सेचनं करोति जी तद्भवति मेढ्रं। मेढ्रम् इत्युक्ते शिश्न इन्द्रियं जननेन्द्रियं, मेढ्रं। पत धातोः ष्ट्रन् प्रत्यये कृते सति पत्रं, पतति अनेन इति पत्रं। पत्रं। पत्रम यद्यपि विग्रहः अन्यद् भवितुं शक्नोति, शब्दस्य प्रसिद्धिः अन्यस्मिन् अर्थे वर्तते। पत्रम् अस्य शब्दस्य अर्थः वर्तते वृक्षस्य पर्णः, तेन पतति वा, पत्रेण पतति अनेन। पत्रशब्दस्य अर्थः कः भवति, पतति अनेन। यत् पतनस्य साधनं वर्तते, पत्रं पतनस्य साधनं वा पत्रं पतनक्रियायाः कर्ता वर्तते, पतन क्रिया कृत कर्ता वर्तते। पत्रं पतति, पतति पत्रं वृक्षस्य पत्रं पतति पतति। मम कथनस्य अभिप्रायः वर्तते, अत्र प्रत्ययः तु विहितः करणार्थे, करणार्थे किन्तु अत्र करण अर्थः न तावत् सम्बद्धः भवति। जी अतः व्युत्पत्तिः भवतु कथमपि, किन्तु कदाचन शब्दः कस्मिंश्चित् अर्थे रूढः भवति, तत्र व्युत्पत्तिदृष्ट्या अपरः अर्थः आगच्छति, शब्दस्य प्रसिद्धिः अपरस्मिन् अर्थे वर्तते। यथा गौः, गौः गो शब्दः वर्तते, गौः गावौ गावः। गौः शब्दस्य व्युत्पत्तिः का वर्तते, गाम गच्छति इति गौः। गमेर् डोस्, गम धातु डोस् प्रत्यये कृते सति गो शब्दः निष्पन्नः भवति। तत्र यः गमनशीलः वर्तते स भवति गो। गोः किं या उपविष्टा वर्तते सा गो न वर्तते वा, वर्तते वर्तते। अतः तत्र गो शब्दस्य व्युत्पत्तिः भवतु अन्यत्, किन्तु प्रसिद्धिः पशुविशेषे वर्तते। तदेव अत्रापि पत्रशब्दस्य अर्थः वर्तते पर्णः, व्युत्पत्तिस्तु भवति पतति अनेन इति पत्रं। यत् पतनक्रियायाः करणं तत् पत्रं। दंश धातोः ष्ट्रन् प्रत्यये कृते सति, हे विक्षिप्त मा भव, एकवारम्, अन्यथा त्वं तव कार्यं कृत्वा पुनः अन्तः आगच्छ। दंश धातुर्वर्तते,
दंश दशने इत्यस्मात् धातोः ष्ट्रन् प्रत्यये कृते सति दंश जी ष्ट्रन् प्रत्ययस्य त्र अवशिष्यते दंश त्र शकारस्य व्रश्च भ्रश्च सृज मृज यज राज भ्राज छशां शः सूत्रेण शकारः भवति पुनः ष्टुनाष्टुः सूत्रेण त्रन् प्रत्ययस्य तकारस्य स्थाने टकारः दंष्ट्रा दंष्ट्र इति जातम् अजाद्यत टाप् इति सूत्रेण टाप् प्रत्यये कृते सति दंष्ट्रा शब्दः भवति केचन शब्दाः स्वभावतः एव स्त्रीलिङ्गे वर्तन्ते केचन शब्दाः नपुंसकलिङ्गे केचन पुल्लिङ्गे भवन्ति द्रष्टा तु यज्ञ द्रष्टा न अत्र भवान् यथा उच्चारयति तथा शब्दः वर्तते वा दंष्ट्रा दंष्ट्राकरालानि भयानकानि केचित् विलग्नादशनान्तरेषु दंष्ट्रा दशति अनेन इति दंष्ट्रा दाढे पशूनाम् अग्रे ये चत्वारः वा ततोपि अधिका चत्वारः एव दन्ताः सन्ति येन ते मांसस्य कर्तनं कुर्वन्ति तस्य नाम वर्तते दंष्ट्रा पशूनाम् अग्रे वर्तते पशूनां दंष्ट्राः अग्रे भवन्ति अस्माकं दंष्ट्राः पृष्ठे वर्तन्ते अत्र यतः अस्माकम् आहारः भोजनं मांसः न वर्तते अपि तु वयं शाकाहारिणः स्मः अतः अस्माकं दंष्ट्राः अत्र वर्तन्ते सर्वेषां दन्तानां पृष्ठे किन्तु ये मांसाहारिणः प्राणिनः तेषां दंष्ट्रा अग्रे सन्ति अस्माकं दंष्ट्राः न दृष्टा भवन्ति इति मुखं यदि वयम् उद्घाटयामः तदा कदाचन अपरः द्रष्टुं शक्नोति किन्तु पशूनां यः दंष्ट्राः सन्ति ताः तु अग्रे एव वर्तन्ते अग्रिमः ये दन्ताः तेषां नाम वर्तते दंष्ट्रा तान् दृष्ट्वा एव वयं बिभीमः शूणां कुक्कुराणां वा किं बिडालीनां ये पशवः सन्ति तेषां दंष्ट्रः वर्तन्ते दशति अनेनेति दंष्ट्रा तदनन्तरं नः बन्धने धातोः ष्ट्रन् प्रत्यये कृते सति नः बन्धने ष्ट्रन् अत्र एषापि शङ्का आसीत् दंष्ट्रा अत्र प्रत्ययः ष्ट्रन् वर्तते यदि ष्ट्रन् प्रत्यये वर्तते ष्ट्रन् प्रत्यये षित् अस्ति षकारस्य इति संज्ञा वर्तते अतः अस्मात् शब्दात् स्त्रीत्वविवक्षायां ङीष् प्रत्ययः स्यात् षित् गौरादिभ्यश्च सूत्रेण ङीष् स्यात् किन्तु अत्र टाप् एव कृतः भवति तत्र बहूनि अपवादसूत्राणि अत्र सन्ति मध्ये मध्ये अतः दंष्ट्रा अस्मात् शब्दात् स्त्रीत्वविवक्षायां कः प्रत्ययः कृतः टाप् प्रत्ययः एव कृतः ङीष् प्रत्ययः न कृतः ङीष् प्रत्ययः कर्तव्यः आसीत् किन्तु न कृतः सित् तो सर्वत्र न ष्ट्रन् प्रत्ययः तदेव अहं वदामि षित् वर्तते सर्वत्र स्त्रीत्वविवक्षायाम् अत्र ङीष् स्यात् किन्तु न कृतः तस्मात् न कृतः तर्हि तत्र भवेत् किमपि निषेधकं सूत्रं वार्तिकं वा तेन अत्र न भवति ङीष् प्रत्ययः नान्तः प्रत्ययः तु न वर्तते न ङीष् एव प्राप्तः किन्तु टाप् कृतः यथा अग्रे पश्यन्तु ङीष् कृतः वर्तते ङीष् प्रत्ययः नः धातोः ष्ट्रन् प्रत्यये कृते सति नः त्र इति स्थितिः नः त्र हकारस्य स्थाने नहोधः सूत्रेण किं भवति धकारादेशः भवति नहोधः धकारादेशे सति नध् अग्रे त्र त्र नध् त्र इत्यस्यां स्थितौ किं सूत्रं प्रवर्तते धोधः इति सूत्रेण त्रन् प्रत्ययस्य तकारस्य स्थाने अपि धकारः भवति तदा स्थितिः का नध् त्र ध्र ध्र नध् ध्र नध् ध्र तदनन्तरं किं सूत्रं प्रवर्तते जलां जश् झषि झलां जुष्वन्ति झलां जश् झषि झषि परे सति ध्र प्रत्ययस्य धकारः तस्मिन् परे सति पूर्वधकारस्य झल प्रत्ययहारस्थस्य धकारस्य स्थाने जश् आदेशः भवति दकारादेशः भवति नध्र इति प्रातिपदिकं
तस्मात् प्रातिपदिकात् स्त्रीत्वविवक्षायां षिद्गौरादिभ्यश्च सूत्रेण गीष् प्रत्यये कृते सति रूपं सिद्ध्यति नध्री नध्री इति रूपं नध्री नः बन्धने नहति अनेन इति अनया इति नध्री इति भवति रज्जुः अस्यापि अर्थः रज्जुः येन बन्धनं क्रियते सा या रज्जुः सा भवति नध्री नध्री अग्रे करणार्थे एव इत्र प्रत्यय विधानाय सूत्रं वर्तते अब तस्य लम्बायमानस्य सूत्रस्य विचारः समाप्तः दाम्नि शस यु युजस्तु तुद सि सिच मिह पत दशनः करणे सूत्रं समाप्तम् अर्ति लु धु सु खन सहचर इत्रः अर्त्री लू धू सु खन सहचर इत्रः अर्ति लु धु सु खन सहचरः पंचमी विभक्तेः एकवचनम् इत्रः प्रथमा विभक्तेः एकवचनम् अर्ति धातुः रि धातुः वर्तते रि गतौ समाहारद्वन्द्व समासः वर्तते रि धातुः लु लुञ् छेदने धुञ् विधूनने कंपने तदनन्तरं शु प्रेरणे धातुः खण खणुविदारणे अवदारणे शहमर्षणे चरगतिभक्षणयोः सप्त धातवः सन्ति एतेभ्यः सप्तभ्यः धातुभ्यः करणार्थे इत्र प्रत्ययः स्यात् इत्र प्रत्ययः विधीयते अरित्रं ऋच्छति अनेन इति अरित्रम् रि धातोः इत्र प्रत्यये कृते सति सार्वधातुकार्धधातुकयोः सूत्रेण गुणः भवति अग्रे इत्र अरित्र प्रातिपदिकं तस्य प्रातिपदिकस्य प्रथमा विभक्तौ एकवचने रूपं भवति अरित्रं ऋच्छति अनेन इति अरित्रम् अस्य शब्दस्य अर्थः वर्तते नौकादण्डः यः वर्तते नौकादण्डः येन नौकायाः चालनं क्रियते सः यः दण्डः भवति तस्य दण्डस्य चप्पु तस्य नाम वर्तते अरित्रं चप्पु पप्पु यः कोऽपि पप्पु तु चालयति चप्पुना अरित्रं लुञ् धातोः इत्र प्रत्यये कृते सति सार्वधातुकार्धधातुकयोः गुणः एचो यवायावः सूत्रेण अवादेशे सति लवित्रं लुनाति अनेन इति लवित्रं लुनाति अस्यापि अर्थः अस्य अर्थः भवति छुरिका येन कर्तनं क्रियते तद् भवति लवित्रं छेदनशस्त्रं येन छेदनं क्रियते तद् भवति लवित्रं धूय् कंपने अथवा धूय् विधूनने विचालनं चालनं हिलाना अस्मिन् अर्थे वर्तते धूय् धातुः अस्मात् धातोः इत्र प्रत्यये कृते सति अत्र गुणः न भवति धू धातुः गुणः न भवति तुदादिगणस्य अयं धातुः अत्र गुणः न भवति अपितु अत्र वङ्गादेशः भवति गुणनिषेधस्य किं कारणम् इत्यपि अत्र द्रष्टव्यं न वा कदाचन गाङ्कुटादिभ्यो इणिङ्गित् कुटादि गणे यदि अयं धातुः तर्हि अस्मात् धातोः विहितः इतणित् भिन्न प्रत्ययः ङित्वद् भवति प्रत्यय कीदृश भवति ङित्वद् भवति तेन अत्र किङिति च इति सूत्रेण गुणस्य निषेधः भवति गुणस्य निषेधे सति अचिष्णु धातु भ्रुवां ब्यूरि अङ्गुवङ्गौ सूत्रेण वङ्गादेशे सति धुवित्रम् इति रूपं धुनोति अनेन इति धुवित्रम् इति रूपसिद्धिर्भवति धुवित्रम् इत्युक्ते येन चालनं क्रियते व्यजनं धुवित्रम् अस्य शब्दस्य अर्थः वर्तते व्यजनम् अग्रे व्यजनं पङ्खः अग्रे शु प्रेरणे धातुर्वर्तते अस्मात् धातु इत्र प्रत्यये कृते सति सार्वधातुकार्धधातुकयोः सूत्रेण गुणः एचो यवायावः सूत्रेण अवादेशः सवित्रं किं रूपं भवति सवित्रं शु प्रेरणे धातुः
सुवति सुवति सुवतः सुवन्ति सुवन्ति सुवति अनेन इति सवित्रम् सवित्रम् इत्युक्ते येन प्रेरणा दीयते तद्भवति सवित्रम् सवित्रम्। अत्र लिखितं दशमक्रमाङ्कस्य टिप्पण्यां लिखितं कुटादित्वात् प्रत्ययस्य ङित्वे उवङ् द्वित्रम् इत्यत्र अयं धातु कुटादिगणपठितः वर्तते तेन प्रत्ययः ङित् भवति तस्य च ङित्वात् उवङ्गादेशः भवति इति उक्तम् अत्र लिखितं। द्वित्रं व्यजनं तस्यार्थोऽपि लिखितः अस्ति द्वित्रं व्यजनं तद् यद् रचितं मृगचर्मणा रचितं यद् व्यजनम् इति लिखितमस्ति तत्र। सवित्रं मृगचर्मणा व्यञ्जनं मृगचर्मेण निर्मितं यद् व्यजनं वर्तते तस्य अर्थः द्वित्रम् इति कृतं। मृगचर्मणा कृतं तथैव किं तत्र वयं पत्रं गृहीत्वापि अनेन प्रकारेण चालनं यदि कुर्मः किं भवति हस्तव्यजनं तद् विद्युत् निर्मितव्यजनं न विद्युत् माध्यमेन चलति तद् न व्यजनं यद् एकम् आगच्छति ये जनाः सामान्यः वराकः वा यत्र विद्युतः व्यवस्था न वर्तते किन्तु औष्ण्यम् अधिकं भवति तर्हि तत्र हस्तव्यजनं यद् वर्तते तद् भवेत् तद् मृगचर्मनिर्मितं। सवित्रं सवित्रम् अस्य शब्दस्य अर्थः भवेत् सूर्यभगवान् एव येन सर्वेषां कर्मणि प्रेरणा दीयते तत् सवित्रम्। तदनन्तरं खनित्रं खनति अनेन इति खनित्रम् इत्युक्ते उद्दालः येन खननं क्रियते तत् खनित्रं भवति उद्दालादिकं। सः धातोः इत्र प्रत्यये कृते सति भवति सहित्रम् सहित्रम् इत्युक्ते भवति सहनशक्तिः अस्माकं या सहनशक्तिः वर्तते वयं सहामहे न वा यदि ईषत् दुःखमपि आगच्छति चेत् वयं तस्य सहनं कुर्मः ईषत् शैत्यम् अधिकं भवति तस्य सहनं वयं कुर्मः किन्तु यः बहु रुग्णः वर्तते बहु वृद्धः वर्तते सः एतत् शैत्यं सोढुं न शक्नोति किमर्थं तस्मिन् सहनशक्तिः नास्ति इति। सहित्रम् इत्युक्ते सहनशक्तिः। तदनन्तरं चर धातुः इत्र प्रत्यये कृते सति भवति चरित्रं प्रसिद्धः शब्दः वर्तते चरित्रम् इत्युक्ते आचरणं वृत्तान्तः तस्य जीवनचर्या तेन कथं जीवनं जीवितं तद्यद् भवति तच्चरित्रम्। अन्तिमः शब्दः अयमपि समाप्तः। अन्तिमं सूत्रम् अस्य प्रकरणस्य पुवः संज्ञायां पुवः पू धातोः पुवः पंचमी विभक्ते एकवचनं संज्ञायां सप्तमी विभक्ते एकवचनं पुवः पुञ् पवने अस्मात् धातोः संज्ञा गम्यमाने सति इत्र प्रत्ययः स्यात्। पंचमी अर्थे षष्ठी पंचमी अपि एतादृशी एव भवति पंचमी पुवः पू धातोः विप् प्रत्यये कृते सति पू धातोः विप् प्रत्यये यदि क्रियते तदा प्रातिपदिकं किं भवति पू धातु दीर्घान्तः पुञ् पवने पुनाति तत्र ह्रस्वः सूत्रेण क्रियते पुवादिभ्यः सूत्रेण पुवादीनां ह्रस्वः किन्तु धातुस्तु दीर्घः वर्तते पूय् पवने अथवा पूङ् पवने इति क्रियादिगणस्यापि एकः धातुः भ्वादिगणस्यापि अपरः धातुर्वर्तते धातुः दीर्घान्तः वर्तते पू क्विप् प्रत्यये कृते सति पू इति एव प्रातिपदिकं तस्य षष्ठी वा पंचमी विभक्तेः एकवचने किं रूपं पू अस्मात् धातोः किं प्रातिपदिकात् गसि प्रत्यये परे सति अस् अवशिष्यते अचिष्णु धातु भ्रुवां व्योर्यङ्गुवङ्गौ सूत्रेण अवङ्गादेशः भवति पू अस् प्रत्ययस्य मेलने सति पुवः पुञ् धातोः संज्ञा गम्यमाने सति इत्र प्रत्ययः स्यात् इत्र प्रत्ययः विधीयते इत्र प्रत्यये कृते सति सार्वधातुकार्धातुकयोः सूत्रेण गुणः भवति एचो यवायावः सूत्रेण
अवादेश अवादेश। भवति। पवित्र प्रथमा विभक्ति एकवचने पवित्रम। पवित्रम। पवित्रम इत्युक्ते संज्ञा वर्तते एषा। पवित्रम एतत् कस्य संज्ञा वर्तते? पवित्री। पूजा समये यजमानः यद् धारणीयं भवति, भवन्तः यद् धारयन्ति, ओ पवित्रीं धारयन्तु। पवित्रीम् इति पवित्रं। कुशनिर्मितः यः वर्तते, कुशनिर्मितं यत् पवित्रम्। अपवित्रम अपि इत्र प्रत्यये। तत्र पवित्र शब्दः वर्तते। पवित्रं गङ्गायाः जलं पवित्रं भवति। पवित्रम् इत्युक्ते किं भवति? दोषहारकं शुद्धिकारकं यद् तदेव। इत्र प्रत्ययकरणार्थे एव येन शुद्धीक्रियते। शुद्धे यत् साधनं वर्तते। गङ्गाजलं पवित्रं। गंगाजल पवित्र करने इत्युक्ते किं वर्तते? शुद्धेः साधनं वर्तते। पापनिवृत्तेः साधनं वर्तते। पवित्र शब्दस्य प्रयोगः क्रियते। महापुरुषाः पवित्राः भवन्ति इति पूर्वकृदन्तप्रकरणम्। अनेन प्रकारेण पूर्वकृदन्तप्रकरणं समाप्तम्। इदानीं बहु लघु प्रकरणं वर्तते। अथोणादयः। अथोणादयः। अथ उणादयः। उणादिप्रकरणस्य प्रारम्भः क्रियते। केवलम् एकमेव सूत्रम् अत्र विचार्यते उणादिप्रकरणस्य। क्रीवापाजिमि स्वदी साध्य शुभ्य उण्। क्रीवापाजिमि स्वादि साध्य शुभ्य उण्। क्रीवापाजिमि स्वदी साध्य शुभ्यः पंचमी विभक्ति बहुवचनम्। उण् इति प्रथमा विभक्तेः एकवचनम्। क्री वा पा जी मी स्वदी साधि अशु अष्टधातवः। एभ्यः धातुभ्यः उण् प्रत्ययः विहितः। अनेन प्रथमेन उणादिसूत्रेण। उणादि यत् प्रकरणं तस्य प्रकरणस्य प्रथमम् इदं सूत्रम्। उणादि अर्थ क्या है मतलब? उण् आदिर् एषाम्। उण् अयमेव प्रत्ययः वर्तते। अयं प्रत्यय आदिः वर्तते एषां प्रत्ययानां। ते प्रत्ययाः उणादयः। उणादयः प्रत्ययाः। प्रथमः प्रत्ययः वर्तते उण्। क्री धातोः उण् प्रत्यये सति करोति इति कर्तृर्थे भवति उण् प्रत्ययः। उण् प्रत्ययस्य उकारः अवशिष्यते। सार्वधातुकार धातुकयोः सूत्रेण प्राप्तः, किन्तु अचोर्णिति सूत्रेण वृद्धिर्भवति। वृद्धिर्भवति। वृद्धौ सत्यां कार् उण् प्रत्यये मिलिते सति कारु प्रातिपदिकं। प्रथमा विभक्ति एकवचने कारुः। द्विवचने किं रूपं भवेत्? कारौ। नहीं रामोदेव घर्षणं सर्वेषां शब्दानां। इसी वजह से गुरु जैसे चलेगा। हाँ? गुरु के जैसे। हाँ। कारु। कारुः कारु कारवः। कारुं कारू कारून् कारुणा कारुभ्यां कारुभिः कारुणे कारुभ्यां कारुभ्यः। कारुः नहीं कारो। कारोः। विसर्ग अस्ति न वा? कारोः। कारोः कारुभ्यां कारुभ्यः कारोः। कारवोः। कारवोः कारूणां कारवी नहीं कारौ। कार्बोः कारुषु। अनेन कारुः। वा धातोः उण् प्रत्यये कृते सति वा गतिगन्धनयोः। वा धातोः उण् प्रत्ययः वा उण् प्रत्ययणित् वर्तते। अत्र आकारान्तः धातुः वर्तते अयम्। अस्य धातोः युक् आगमः भवति। आतो युक् चिण्कृतोः इति सूत्रेण युक् आगमे सति वाय् अग्रे प्रत्यय वर्तते उण्। उण् प्रत्ययस्य उकारः अवशिष्टः। वायु सुप्रत्ययः तस्य स्थाने विसर्गे च सति वायुः। वायु वायवः। वायवः। वायुं वायु वायून्। अस्य षष्ठी विभक्ते द्विवचने किं रूपं वायु शब्दस्य? वायवोः। वायवोः। सप्तमी विभक्ति एकवचने वायौ। वायौ। पंचमी विभक्ति एकवचने वायोः। चतुर्थी विभक्ति एकवचने वायुना नहीं वायवे। वायवे। तृतीया विभक्ति एकवचने वायवान। वायवान। तृतीया विभक्ति एकवचने गुरु शब्द वायुना। वायुना।
अग्रे पा धातुर्वर्तते पा धातो उण प्रत्यये कृते सति युक् आगमः भवति आतो युक् चिणिकृतोः सूत्रेण पायुः पातीति पायुः पायुः पारक्षणे यः रक्षणं करोति स भवति पायुः पायु शब्दस्य कः अर्थः गुदा यदा अस्माकं मल त्यागाय यद् इन्द्रियं तस्य नाम वर्तते पायुः तद् कथं रक्षति अस्मान् पायु इन्द्रियं कथं रक्षणं करोति कपड़ा सपड़ा ढक अरे तद् रक्षणं वयं तस्य कुर्मः तद् अस्माकं किं रक्षणं करोति मलमूत्र निष्कासनेन शरीरस्य रक्षणं करोति महत्वपूर्णं वर्तते मलस्य परित्यागः भोजनं यदि न लभेत चलति किन्तु यद् गृहीतं भोजनं तस्य यद् मलं निर्मितं तस्य मलस्य यदि बहिर्गमनं न भवति तदा एव सर्वे रोगाः आगच्छन्ति सर्वेषां रोगाणां मूलं वर्तते किम् उदरस्य अशुद्धिः मलमूत्रस्य बहिर्निष्कासनं यदि न भवति तदा एव रोगः अतः पायु इन्द्रियं शरीरं रक्षति न वा रक्षति पातीति पायुः गतम् जी धातोः उण प्रत्यये कृते सति अचोणिति सूत्रेण वृद्धिर्भवति जै एचो यवायावः सूत्रेण आयादेशे सति जायुः जयति इति जायुः इत्युक्ते औषधं कं जयति औषधं रोगान् जयति जायुः जायुः शब्दस्य अर्थः औषधं मी धातुर्वर्तते डुमि प्रक्षेपणे मी धातोः उण प्रत्यये कृते सति वृद्धिः अयादेशश्च भवतः मायुः किं रूपं मायुः मीनाति प्रक्षिपति इति मायुः सेचने नास्ति डुमि प्रक्षेपणे माङ् माने डुमि प्रक्षेपणे किन्तु अत्र मी लिखितं वर्तते न तु मा धातुः अतः डुमीय प्रक्षेपणे मीनाति मिनोति क्रियादिगणे अपि वर्तते स्वादिगणे अपि अयं धातुः अस्मात् धातोः उण प्रत्यये कृते सति मायुः माति मिनोति इति मायुः यः प्रक्षेपं करोति शरीरे यद् औष्ण्यं वर्तते तस्य निष्कासनं बहिः प्रक्षेपणं यत् करोति तद् भवति मायुः इत्युक्ते पित्तं वमनम् इत्यादिकं यद् भवति तस्य किं कारणं वर्तते पित्तकारणेनैव भवति वमनं तद् बहिः निष्कासयति द्वारद्वयं वर्तते न वा अन्तः यः मलं वर्तते तस्य बहिः निष्कासनाय अधस्तात् अथवा उपरिष्टात् बहिरागच्छति मलं तृतीयमपि स्थानं वर्तते तत्तु अधः निर्मितं मलनिष्कासनाय नास्ति नवसु द्वारेषु तत्तु मलः वर्तते एव मलं किन्तु प्रामुख्येन यद्वयं भक्षितवन्तः तस्य निष्कासनाय स्थानद्वयं वर्तते तदनन्तरं स्वद धातुर्वर्तते स्वद धातो उण प्रत्यये कृते सति स्वादुः इत्युक्ते स्वादिष्टं स्वद आस्वादने धातुर्वर्तते स्वादिष्टं यद्वर्तते अग्रे धातुः वर्तते साध संसिद्धौ धातुः साध धातोः उण प्रत्यये कृते सति किं रूपं साधुः साधनोति परकार्यम् इति साधुः परेषां कार्यं यः साधनोति अन्यस्य कार्यं यत् साधयति अन्यं पुरुषं भगवन्तं प्रापयति अतः स भवति साधुः अथवा परं कार्यं साधयति परं प्रकृष्टं कार्यं यः सिद्धं करोति जीवनस्य प्रकृष्टं कार्यं किं वर्तते भगवत् प्राप्तिः यः करोति स भवति साधुः केवलं वस्त्रान् मलिनीकरोति कषायेन स न भवति साधुः वस्त्राणि सन्ति तानि शुक्लवस्त्राणि कीदृशानि करोति काषायानि करोति काषायवस्त्रकृतेन स साधुर्भवति वा न साधु इत्युक्ते अन्तःकरणस्य मलं ये कामादय वर्तते तानि यः नाशयति भगवन्तं यः प्राप्नोति सः भवति साधुः साधनोति इति साधनोति परकार्यम् अन्तिमः धातुर्वर्तते अश धातौ उण प्रत्यये कृते सति आशु इति रूपं सिद्ध्यति अतः उपधायाः सूत्रेण वृद्धिर्भवति
आशु आशु इति अव्ययं वर्तते अस्य अर्थः भवति शीघ्रम् आशु शीघ्रम् एकः बहु सुन्दरः श्लोकः वर्तते अतः अहं वदामि भवतां कृते आवश्यकः अतः मनुस्मृते एकः श्लोकः वर्तते यस्मिन् आशु शब्दस्य प्रयोगः वर्तते ब्राह्मणान् विषयीकृत्य वर्तते अतः वदामि सर्वे अत्र श्रोतारः ब्राह्मणाः सन्ति अतः यो नधीत्य द्विजो वेद मन्यत्र कुरुते श्रवं स जीवन एव शूद्रत्वम् आशु गच्छति सान्वयः सम्यक् प्रकारेण श्रुत्वा अस्मिन् मार्गे एव चलन्तु यः ब्राह्मणः वेदान् अनधीत्य वेदस्य अध्ययनम् अकृत्वा अन्यत्र श्रमं करोति आङ्ग्लभाषादिकं पठति योगा अन्यत् किमपि अनावश्यकानि ज्ञानानि अर्जयति यः ब्राह्मणः संस्कृतविद्यां परित्यज्य सः ब्राह्मणः जीवनेव शूद्रत्वं जीवितकाले एव स शूद्रः भवति शीघ्रं समयः नास्ति तस्य कृते तथा च स केवलम् एकाकी शूद्रः न भवति अपि तु सान्वयः कुलेन सह स शूद्रतां प्राप्नोति यः वेदाध्ययनं न करोति स्वस्य शाखायाध्ययनं न करोति संस्कृतं न पठति आङ्ग्लभाषायां बहु विद्वान् वर्तते मूर्खः अस्ति आङ्ग्लभाषा किं संस्कृतभाषा अस्माकं भाषा वर्तते तां विहाय अन्यत्र परिश्रमं करोति स ब्राह्मणः नास्ति स म्लेच्छः वर्तते इति मनुस्मृतिकाराः स्वयंभुवमनवः वदन्ति अतः संस्कृतविद्यायामेव परिश्रमः कर्तव्यः न्यूनातिन्यूनं ब्राह्मणैः इति पतञ्जलिमहर्षिणापि उक्तं निष्कारणं षडङ्गो वेदो ध्येयो ज्ञेयश्च किमपि प्रयोजनेन विना षडङ्गसहितस्य वेदस्य अध्ययनं कर्तव्यं ब्राह्मणैः अध्ययनं कर्तव्यं विशेषेण ब्राह्मणानां कृते एतदुक्तमस्ति यतः वर्णेषु सर्वश्रेष्ठः वर्णः वर्तते ब्राह्मणः सर्वे अन्ये वर्णाः ब्राह्मणान् एव अनुसरन्ति यदि ब्राह्मणाः पथभ्रष्टाः भवन्ति तदा अन्ये सर्वे भ्रष्टाः अतः अग्रे गामिनः भवन्तः सर्वे अतः संस्कृतं पठन्तु इति भवन्तः पठन्ति यद्यपि ततोपि पुनः मध्ये एव परित्यागं करिष्यन्ति अतः अहं सतर्कतां करोमि चेतावनी अस्य परित्यागं मा करोतु यद्यपि मरणस्य प्रसङ्गः आगच्छेत् अन्यत् किं श्रेयः स्वधर्मो विगुणः परधर्मात् सुनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अन्यत् किं भवेत् धनस्य प्राप्तिः न भवेत् इति भवतां सापि शङ्का वर्तते कुत्सितविचारधारा वर्तते एषा प्रारब्धे यद् धनं तत् प्राप्तं भवत्येव किमपि पठनेन अन्यत् पठनेन अधिकं धनम् अन्यत् पठनेन न्यूनं धनम् इति मूर्खता वर्तते संस्कृतं ये पठन्ति किं ते धनं न अर्जयन्ति वा ये अन्यां भाषां पठन्ति किं ते बहु धनम् अर्जयन्ति वा इति अपि नास्ति अतः स्वधर्मेण एव मार्गक्रमणं कर्तव्यं चलामः अग्रे पाणिनिमहर्षेः एतत् सूत्रम् उणादयो बहुलम् उणादयः प्रथमाविभक्तेः बहुवचनं बहुलं प्रथमाविभक्तेः एकवचनम् एते उणादयः प्रत्ययाः बहुलतया भवन्ति उणादयः प्रत्ययाः बहुलतया भवन्ति इत्युक्ते येभ्यः एते विहिताः तेभ्यः न भवन्ति येभ्यः न विहिताः तेभ्यः अपि भवन्ति येभ्यः विहिताः तेभ्यः विकल्पेन भवन्ति येभ्यः विहिताः तेभ्यः नित्यमपि भवन्ति क्वचित् प्रवृत्तिः क्वचित् विभाषा क्वचिदन्यदेव विधिर्विधानं बहुधा समीक्षा चातुर्विधं बाहुलकं वदन्ति एते वर्तमाने संजायाञ्च बहुलं स्युः एते उणादयः प्रत्ययाः वर्तमाने भवन्ति संजागम्यमाने च बहुलं यथा स्यात् तथा भवन्ति बहुलतया भवन्ति एते प्रत्ययाः केचित् अविहिता अपि ऊह्याः केचित् उणादयः प्रत्ययाः यद्यपि विहिताः न सन्ति इत्युक्ते सूत्रेण तेषां विधानं न कृतं ततोपि तेषां कल्पना कर्तव्या कोऽपि शब्दः संस्कृतशब्दः वर्तते तस्य व्युत्पत्तिः वयं कर्तुं शक्नुमः कल्पनां कुर्वन्तु यः कश्चन शब्दः वर्तते तत्र कल्पनां भवितुं शक्नोति पुस्तकम् इति शब्दः वर्तते यदि अस्य सिद्धिं वयं कर्तुं इच्छामः तर्हि कथं कर्तव्यम् अत्र पुञ् पवने धातोः किं कुर्वन्तु स्तकन् प्रत्ययं कुर्वन्तु
अस्तु स्तकन् प्रत्यये कृते सति अपि किं भवति तस्मिन् प्रत्यये परे सति गुणः प्राप्तः भवति तर्हि किं करोतु तत्र निषेधाय तादृशम् अनुबन्धं योजयतु येन गुणः न भवेत् स्तकन् न स्तकक् इति करोतु स्तकक् कित् प्रत्यये परे सति गुणः स्यात् वा न तथा च ह्रस्वश्च पुनि धातुर्दीर्घः वर्तते ह्रस्वं करोतु पुनाति इति पुस्तकं यत् पवित्रं करोति तद् भवति पुस्तकम् इति यस्य कस्यचित् शब्दस्य व्युत्पत्तिं वयं कल्पयितुं शक्नुमः एतदेव उणादिशास्त्रं वर्तते इति एकस्मिन् सूत्रे एकस्मिन् श्लोके अत्र उणादीनां विषये उक्तम् उणादि इत्युक्ते किं वर्तते तस्य विषये यः अन्तिमः श्लोकः एषः अन्तिमः श्लोकः संज्ञासु धातुरूपाणि प्रत्ययाश्च ततः परे संज्ञासु धातुरूपाणि प्रत्ययाश्च ततः परे कार्याद्विद्यादनुबन्धमेतच्छास्त्रमुणादिषु विद्यादनुबन्ध मेतच्छास्त्रमुणादिषु संज्ञासु ये संज्ञा शब्दाः वर्तन्ते एकेचन शब्दाः घटः पटः इत्यादयः शब्दाः तेषु संज्ञाशब्देषु धातुरूपाणि प्रकल्प्य तत्र धातूनां यत् स्वरूपं तस्य कल्पनां कुर्वन्तु कः धातु भवेत् तत्र यत् किमपि कटः वर्तते वा अत्र कः धातुः वर्तते कटे वस्त्र वर्षा आवरणयोः वर्तते कटधातोः कः प्रत्यये कृते सति कस्मिन् प्रत्यये कृते सति कट इति रूपं सिद्धं भवितुं शक्नोति अच् प्रत्ययं करोतु तथा च अन्यदपि यः कश्चन प्रत्ययः भवेत् येन वृद्धे प्रसङ्गः न आगच्छेत् क्विप् प्रत्यये कृते सति तत् हलन्तं भवेत् कट् अकारोऽपि तत्र अपेक्षते कट धातु क प्रत्ययं योजयतु अट् प्रत्ययं करोतु इति तत्र कल्पना कर्तव्या संज्ञाशब्देषु धातूनां रूपाणां कल्पनां कृत्वा यथा किं वर्तते अजय इति न संज्ञाशब्दः वर्तते अस्य व्युत्पत्तिः कथं यद्यपि वर्तते जी जये धातोः अच् प्रत्यये कृते सति एरच् सूत्रेण अच् प्रत्यये कृते सति जयः इति रूपं भवति जयः न जयः इति अजयः इति अनेन प्रकारेण सिद्धिः किन्तु अन्येन प्रकारेण अपि अजगतौ इत्यस्मात् धातोः अयच् प्रत्ययं करोतु अयति गच्छति इति अजयः सागरः वर्तते तत्रापि किं करोतु धातोः कल्पनां करोतु कः धातुः तत्र वर्तते शो जो यः धातुः वर्तते न शो अन्तःकर्मणि अस्मात् धातोः गरच् प्रत्ययं करोतु शो धातोः गरच् प्रत्यये कृते सति भवति सागरः यद्यपि तत्रापि अस्ति सागरस्य अपत्यं सागरः किन्तु वयम् अन्येन प्रकारेण अपि यः नाशयति भाषणेन सम्बन्धं कटु करोति सः भवति सागरः शो अन्तःकर्मणि धातोः गरच् प्रत्यये कृते सति सागरः अनेन प्रकारेण तत्र संज्ञाशब्देषु धातूनां स्वरूपाणि कल्पयित्वा तदनन्तरं प्रत्ययाः कल्पनीयाः प्रत्ययानां कल्पना कर्तव्या यथा अत्र एकम् उदाहरणं दत्तं किम् उदाहरणं दत्तमस्ति रिफिड्ड रीगतौ धातोः फिड्ड प्रत्यये कृतः कः प्रत्यये कृतः फिड्ड प्रत्ययः किन्तु फिड्ड प्रत्यये वर्तते चेत् गुणस्य प्रसङ्गः तर्हि तत्र किं कर्तव्यं तत्र अनुबन्धस्य योजना कर्तव्या येन गुणः न भवेत् फिड्डक् करोतु फिड्डक् इति कृते सति किं भवति गुणस्य प्रसङ्गः न आगच्छति री धातोः अथवा तत्र गित्वम् इति कल्पनीयं कित्वं कल्पनीयं तेन गुणः न भवति कार्यात् अनुबन्धं विद्यात् कार्यानुसारेण किं कर्तव्यं तत्र अनुबन्धं विद्यात् जानीयात् अनुबन्धस्य विचारः कर्तव्यः कः तत्र अनुबन्धः उचितः भवेत् तादृशम् अनुबन्धं योजयतु एतत् उणादिषु शास्त्रम् एतदेव उणादिषु नियमः वर्तते
इत्थमेव वर्तते। तत्र आचार्येण सूत्राणि लिखितानि सन्ति। शान्तनवाचार्यः वा कस्तस्य नाम आचार्यस्य न स्मरामि इदानीं, येन उणादिसूत्राणि लिखितानि, किन्तु तत्र तेषां सर्वेषां सूत्राणाम् आवश्यकता न वर्तते। वयमपि व्युत्पत्तिं कारयितुं शक्नुमः अनेन प्रकारेण। शब्दं दृष्ट्वा धातुं कल्पयतु, प्रत्ययं कल्पयतु, कार्यानुसारेण अनुबन्धं योजयतु, अभवत् शब्दः निष्पन्नः। शब्दस्य निष्पत्तिः कठिना वर्तते वा? एतदेव उणादिषु शास्त्रम् इत्युक्ते नियमः वर्तते। उणादिशास्त्रापि पतञ्जलि महर्षिणाम् अस्ति तत्र उणादिति लिखितं धातु पाठ गणपाठ सूत्रपाठ तत्र वर्तते, किन्तु ततोपि पाणिनिमहर्षिणा केवलं द्वित्राणि एव सूत्राणि लिखितानि सन्ति। सूचना एव कृता, सर्वाणि सूत्राणि न लिखितानि सन्ति पाणिनिमहर्षिणा। अन्येन आचार्येण सूत्राणि लिखितानि सन्ति। द्विसूत्र उण इत्युक्ते किं वर्तते? 48 सूत्राणि सन्ति। 748 उणादिसूत्राणि वर्तन्ते तत्र लिखितानि, किन्तु तेषां सूत्राणाम् आवश्यकता न वर्तते। केवलं शब्दं दृष्ट्वा एव तत्र धातुरूपं कल्पयतु, प्रत्ययं कल्पयतु, कार्यानुसारेण अनुबन्धं योजयतु, अभवत् शब्दनिष्पन्नः। शब्दस्य निष्पत्तिः भवितुं शक्नोति इति। अहं पूर्वमपि विकासशब्दस्य व्युत्पत्तिं कृत्वा प्रेषितवान् आसम्। किमपि कथमपि वयं कर्तुं शक्नुमः। यदि समासः अस्माकं हस्ते वर्तते वा अयं श्लोकः कण्ठस्थी वर्तते, तदा समस्या न वर्तते। अस्तु, इति उणादयः इति उणादिप्रकरणमपि अस्माकं समाप्तम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।